अथ धर्माचारस्थलम् तस्यैव परकायस्य तस्यैव परकायस्य समाचारोय इष्यते समाचारो यिष्यते स धर्मः सर्वलोकानाम् सधर्मः सर्वलोकानाम् उपकाराय कल्प्यते उपकाराय कल्प्यते अहिंसा सत्यमस्तेयम् अहिंसा सत्यमस्तेयम् ब्रह्मचर्यम् दयाक्षमा ब्रह्मचर्यम् दयाक्षमा दानं पूजा जपो ध्यानं दानं पूजा जपो जपोध्यानम् इति धर्मस्य सङ्ग्रहः इति धर्मस्य सङ्ग्रहः

तस्मात्तमाचरन् विद्वान् तस्मात् तमाचरन् विद्वान् तत् कल्प्यते तत् कल्प्यते अधर्मं न स्पृशेत् किञ्चित् अधर्मं न स्पृशेत् किञ्चित् विहितं धर्ममाचरे विहितं धर्ममाचरे तं च काम विनिर्मुक्तम् तं च काम तमपि ज्ञानपूर्वकम् तमपि ज्ञानपूर्वकम् आत्मवत् सर्वभूतानि आत्मवत् सर्वभूतानि सम्पश्येद् योगवित्तमः सम्पश्येद् योगवित्तमः जगदेकात्मता जगदेकात्मताभावात् जगदेकात्मताभावात् निग्रहादिविरोधतः निग्रहादि विरोधतः एक एव शिवः साक्षात् एक एव शिवः साक्षात् जगदे तदिति स्फुटम् जगदे स्फुटम् पश्यतः किं न जायेत पश्यतः किं न जायेत मम कारो हि विभ्रमः मम कारो हि विभ्रमः धर्म एव समस्तानां धर्म एव समस्तानां यतः संसिद्धिकारणम् यतः संसिद्धिकारणम् निःस्पृहोऽपि महायोगी निःस्पृहोऽपि महा धर्ममार्गं च न त्यजेत् धर्ममार्गं च न त्यजेत् ज्ञानामृतेन तृप्तापि ज्ञानामृतेन तृप्तापि योगी धर्मं न सन्त्यजेत् योगी धर्म सन्त्यजे आचारं महतां दृष्ट्वा आचारं महतां दृष्ट्वा प्रवर्तन्ते हि लौकिकाः प्रवर्तन्ते हि लौकिका प्रवर्तन सदाचारप्रियः शम्भुः सदाचारप्रिय शम्भु सदाचारेण पूज्यते सदाचारेण पूज्यते सदाचारं विना तस्य सदाचारं विना तस्य प्रसादो नैव जायते प्रसादो नैव जायते इति धर्माचारस्थलम्